पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापारं नमामि कल्याणं चिन्तरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं